वेल्कम् टु EPG पाठशाला। EPG पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्ययप्रकरणम् अवीभावप्रकरणञ्च समाश्रित्य दशमं पत्रं प्रवर्तते। तत्र स्त्रीप्रत्ययप्रकरणे ऊरु उत्तरपदादौपम्ये इति सूत्रादारभ्य षण्णां सूत्राणाम् अर्थविचारः क्रियते। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा आदौ प्रस्तावना नाम अतीतपाठसम्बन्धत्वेन किञ्चिदेव प्रस्तूयते। उपोद्घातः प्रकृतसूत्रसम्बद्धः, तदनु ऊरु उत्तरपदादौपम्ये संहितशफलक्षणवामादेश्च संज्ञायां शार्ङ्गरवाद्ययोङीन् यङश्चाप् यूनस्तिः इति षण्णां सूत्राणाम् अर्थः विचारयिष्यते। अन्ते पाठस्य सारः इति नाम्ना पाठे यः सङ्ग्रहः तत्र निरूपयिष्यते। अतीते पाठे सूत्रचतुष्टयस्य व्याख्यानं विहितं। यथा पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च, द्वितीयम् इतो मनुष्यजातेः, तृतीयं सूत्रम् ऊङ्मुतः, चतुर्थं पङ्गोश्च इति चतुर्णां सूत्राणाम् अर्थविचारः तत्र कृतः। तदवसरे शुशरस्वकारकारलोपश्च इति वार्तकस्य अनावश्यकता अपि प्रतिपादिता। पाठस्य अन्ते सारः संग्रहेण निरूपितः। अस्मिन् पाठे ऊरु उत्तरपदादौपम्ये इत्यत्र औपम्यपदार्थविचारः कः इति परिशील्यते। संहितशफलक्षणवामादेश्च इत्यत्र गणसूत्रार्थविचारः क्रियते। तदनु संज्ञायाम् इति सूत्रार्थविचारः, शार्ङ्गरवाद्ययोङीन् इति सूत्रे गणसूत्रविचारः, यङश्चाप् इति सूत्रव्याख्यान अवसरे शाद्ययश्चाप् वाच्यः इति वार्तिकस्य आवश्यकता। अन्ते यूनस्तिः इति सूत्रार्थविचारवेलायां प्रातिपदिकग्रहणे लिङ्गविशिष्टस्याप् ग्रहणमिति परिभाषायाः अनित्यत्वं विचार्यिष्यते। एवमाद्याः अंशाः अस्मिन् पाठे भविष्यन्ति। आदौ ऊरु उत्तरपदादौपम्ये इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 69तमं सूत्रमिदम् ऊरु उत्तरपदादौपम्ये। ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनात् इति सूत्रत्रयम् अधिक्रियते। ऊङ्मुतः इति सूत्रात् ऊङ् इति पदम् अनुवर्तते। ऊरु उत्तरपदात् इत्यत्र ऊरु उत्तरपदं यस्मिन् तत् ऊरु उत्तरपदं तस्मात् ऊरु उत्तरपदात् इति विग्रहः। अत्र उत्तरपदम् इति पदं श्रूयते। तेन उत्तरपदेन पूर्वपदस्य आक्षेपः क्रियते। उत्तरपदम् औपम्यम् इत्युक्ते नाम तत्र उपमेयवाचकं भवेत् इत्युक्ते पूर्वपदम् उपमानवाचकमेव। तथा च उपमानवाचि पूर्वपदम् ऊरूत्तरपदञ्च यत् प्रातिपदिकं तस्मात् ऊङ् प्रत्ययः स्यात् इति सूत्रार्थः। करभोरुः इत्युदाहरणम्। करभौ इव ऊरू यस्याः सा इत्यस्मिन्नर्थे बहुव्रीहि समासे करभोरु इत्यत्र ऊरु शब्दः उपमेयवाचकः अन्ते अस्ति। उपमानवाचकः करभा इति पूर्वपदं वर्तते इति हेतोः प्रकृतसूत्रेण ऊङ् वर्ते अकारस्य अनुबन्धलोपे करभोरु ऊ सवर्णदीर्घे करभोरु सुप्रत्यये सर्गे च करभोरुः इति। सत्यं करभो नाम मणिबन्धादाकनिष्ठं करस्य करभो बहिः इत्यमरकोशः। नाम मणिबन्धः इत्युक्ते अयं प्रदेशः भवति।
मणिबन्धात् आकनिष्ठं नाम कनिष्ठाङ्गुली यद्वर्तते तावत्पर्यन्तं यः बहिर्भागः भवति अयं भागः मणिबन्धात् आकनिष्ठं करस्य करभो बहिः इति। अनन्तरम् औपम्ये इत्युक्त्या वृत्तौ ऊरु यस्याः सा इत्यत्र औपम्यं नास्ति इति हेतोः अस्य सूत्रस्य अपरवृत्त्या वृत्तोरुः इति ह्रस्वोकारान्त एव भवति। अत्र शेखरकाराः ऊरोत्तरपदादौपम्ये उपमीयते अनया इत्युपमा उपमानम् इत्यर्थः। तद्भावः औपम्यं नाम उपमानत्वम् एवञ्च तद्बोधकात् ऊरोत्तरपदात् इत्यर्थः। उत्तरपदाक्षिप्तं पूर्वपदं प्रत्यासत्य उपमानवाच्येव अतः करभोपमूरुः इत्यत्र न तदाह उपमानवाचीति। करभेति मणिबन्धादाकनिष्ठं करबहिर्भागः करभः तद्वत् ऊरु यस्याः इत्यर्थः। उपमीयते असौ इत्युपमा उप इत्युपसर्गपूर्वकात् मां मान इत्यस्मात् धातोः आतश्चोपसर्गे इति सूत्रेण बाहुलकात् करणे अङ्गप्रत्ययः विधीयते। एवम् उपमा इति उपमानम् इत्यर्थः। ततः उपमा इत्यस्मात् प्रातिपदिकात् भावार्थे गुणवचनब्राह्मणादिभ्यः कर्मणि चेति सूत्रेण शै प्रत्ययः। शै प्रत्यये शकार यकार णबन्धलोपे उपमा य तद्धितेष्वचामादहि आदिवृद्धि औपमा य यस्येति चाकारलोपे औपम्य सुपि अमादेशे पूर्वपि च औपम्यम् इति। औपम्यम् उपमानत्वम् इति। पूर्वपदम् आक्षिप्यते इति पूर्वमुक्तम्। उपमान उपमेय भावबोधकात् ऊरोत्तरपदात् ऊङ् इत्यर्थः। यथा करभोरुः इत्यत्र उपमानोपमेय भावः औपम्यं तत्र वर्तते अतः ऊरूत्तरपदकञ्च वर्तितुः तत्र ऊङ् प्रत्ययः भवति। एवं स्थिते करभोपमे ऊरु यस्याः सा इत्यत्र तु उपमा इति शब्दः श्रूयते किन्तु उपमानोपमेय भावबोधकः शब्दः तत्र नास्ति इति हेतोः तत्र ऊङ् प्रत्ययः न भवति। तेन ह्रस्व उकारान्त शब्दः एव तत्र श्रूयते। अनन्तरं संहितशफलक्षणवामादेयश्च इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे सप्ततितमं सूत्रमिदं संहितशफलक्षणवामादेयश्च इति। संहितशफलक्षणवामादेः च इति पदविभागः द्विपदं सूत्रमिदं। ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जने सूत्रत्रयम् अधिक्रियते। अत्र संहितश्च शफश्च लक्षणञ्च वामश्च संहितशफलक्षणवामाः संहितशफलक्षणवामाः आदिः यस्मिन् तत् संहितशफलक्षणवामादेः यस्मिन् सः वामादेः इत्यर्थः। अनया रीत्या द्वन्द्वगर्भितबहुव्रीहि समासः अत्र। ऊङ्मुतः इति सूत्रात् ऊङ् इति पदम् अनुवर्तते। ऊरूत्तरपदाद् औपम्ये इति सूत्रात् ऊरूत्तरपदादित्यनुवर्तते। तथा च संहितादिपूर्वपदकात् ऊरूत्तरपदकात् नाम संहिता शफ लक्षण वाम इति चत्वारि पदानि यत्र पूर्वपदत्वेन भवन्ति। ऊरु इति उत्तरपदं भवति चेत् तादृशप्रातिपदिकात् ऊङ् प्रत्ययः। यथा संहितोरुः संहितौ ऊरु यस्याः सा। एवं शफाविव ऊरु यस्याः सा शफोरुः। एवं स्थिते लक्षणोरुः इत्यत्र लक्षणम् अस्य अस्ति इति लक्षणः। अनन्तरं लक्षणोरुः इति। वाम वामशब्दस्य अत्र सुन्दरः इत्यर्थः। कथम् इत्युक्ते
वामं संख्ये प्रतीपे च द्रविणीता च सुन्दरे इति कोशः। वामशब्दः सांख्ये प्रतीपः इत्यस्मिन्नर्थे द्रविणम् इत्यस्मिन्नर्थे अतिसुन्दरे च अर्थे वर्तते। तथा च वामौ ऊरु नाम सुन्दरौ ऊरु यस्याः सा वामोरुः इत्यर्थः। अत्र वार्तिकं सहितसहाभ्याञ्च एवं स्थिते सहितशब्दः यत्र पूर्वपदं भवति सः इति शब्दः यत्र पूर्वपदं भवति ऊरु उत्तरपदं भवति तत्रापि ऊङ् प्रत्ययः भवति। यथा सहितोरुः इति नाम सहेते इति सहौ शः मर्षणे इत्यस्मात् धातोः धात्वादेशः सहितसूत्रेण शस्य स्थाने सकारादेशे नन्दिघरिवचादिभ्यो लृञ्जते सूत्रेण अच् प्रत्ययः सति सः। द्विवचने औ सहौ सहौ ऊरु यस्याः सा सहोरुः। अथवा सः इति शब्दः विद्यमानवाचि ऊर्वतिशय प्रतिपादनम् अत्र क्रियते। नाम सहोरु इत्युक्ते सर्वस्याः अपि स्त्रियाः ऊरु भवतः एव इत्युक्ते अतिशय ऊर्वतिशय प्रतिपादनार्थमिदं सः इति पदम् इति। एवं स्थिते उपचारात् इत्युक्तम् उपचारात् इति शपशब्दप्रवृत्तिनिमित्तस्य ऊरुपदार्थे आरोपादित्यर्थः। एवञ्च समासस्य उपमानोपमेयभाव अबोधकत्वेन न पूर्वसूत्रप्राप्तिः तदारोपे च सह निमित्तम् इत्यन्यत् इति भावः। ननु सह शब्दग्रहणं व्यर्थम् सर्वस्य ऊरुमत्वेन सह शब्दप्रयोगस्य तत्समभिव्याहारे व्यर्थत्वेन सहोरुः इति प्रयोगस्यैव अभावात्। अतः भोः सः शब्दः अत्र सहेते इति सहौ। किं सहेते इत्युक्ते रतिश्रमम् इति शेषः। एवं स्थिते सः नाम विद्यमानौ ऊरु यस्याः इत्यर्थः इति कैयटः अतिरमणीयौ इत्यर्थः इति तदाशयः। यथा कमलानि कमलानि नाम अतीव सुन्दराणि कमलानि इत्यर्थः तद्वत् प्रकृतेऽपि। शभौ इव संसृष्टौ ऊरु यस्याः सा शभोरुः। शपः खुरे गवादीनां मूले विटपिनामपि इति कोशः। शभ इति शब्दः खुरः इत्यस्मिन्नर्थे वर्तते। खुरः इत्युक्ते गवादीनां खुरः इत्यस्मिन्नर्थे वर्तते। एवं विटपिनाम् इत्युक्ते वृक्षाणां मूलम् इत्यस्मिन्नस्य अर्थे शपशब्दः वर्तते इति अर्थद्वयं तत्र उक्तं। गवादीनां खुरः शपः एवं विटपिनाम् अर्थात् वृक्षाणां मूलमपि शपः इति। प्रकृते तु आद्यः अर्थः शपशब्दप्रवृत्तिनिमित्तस्य शपत्वस्य ऊरुपदार्थे आरोपात् अयं प्रयोगः। कथमत्र स्त्रियामयं कथमित्युक्ते शपशब्दप्रवृत्तिनिमित्तस्य शपत्वस्य ऊरुपदार्थे आरोपात् अयं प्रयोगः। अत एव मूले ताविव संसृष्टौ इति नाम यस्याः स्त्रियाः ऊरु संसृष्टौ भवतः तत्र इत्यर्थः। नाम गोः शफौ यथा संश्लिष्टौ नाम समीपे भवतः तद्वत् यस्याः स्त्रियाः ऊरु संश्लिष्टौ तद्वत् इति उपचारात् इत्युक्तम्। शफोरुः समासे उपमानोपमेयत्व अप्रतीत्य न पूर्वसूत्रेण ऊङ्। पूर्वसूत्रेण ऊङ् प्रत्ययः कर्तुं शक्यते किल ऊङ्तः इत्युक्ते उपमानोपमेयभावः समासे तत्र अप्रतीति अत्र तु प्रतीतेति तदर्थमिदम् इति। अनन्तरं सहितसहाभ्याञ्च इति वार्तिकं पठितम्। अत्र प्रश्नः सहितसहाभ्याञ्च इति वार्तिके सहग्रहणं व्यर्थम्। कुतः इत्युक्ते सर्वस्य ऊरुमत्वेन ऊरुसमभिव्याहारे सहेत्यप्रयोगात् कथं सहोरुः इति प्रश्नः। अत्र समाधानम् उच्यते भोः
सह इति न विद्यमानार्थकः किन्तु सहनक्रियार्थ शः मर्षणे पूर्वमुक्तं सहनक्रियार्थकः सहेते इत्यर्थे शः मर्षणे इत्यस्मात् धातोः पचाद्यच् किं सहेते रतिश्रमम् इत्यर्थः कैयटस्तु एवं वदति सः इत्युक्ते विद्यमानौ ऊरु यस्याः सा इत्युक्ते प्रशस्तौ इत्यर्थः अत्र कोशप्रामाण्यम् अहो प्रश्ने वितर्के च सह साकल्य इष्यते विद्यमाने च सादृश्ययोगबद्ध्य समृद्धिषु मेदिनीकोशः पश्यन्तु सह इति अव्ययम् अहो नाम आश्चर्यार्थे प्रश्नार्थे वितर्के साकल्ये विद्यमाने अर्थे सादृश्ये यौगपद्ये समृद्धौ च अर्थे वर्तते प्रकृते सहोरुः इत्यत्र विद्यमानौ इत्यर्थः नाम प्रशस्तौ इत्यर्थः तत्र उक्तम् समृद्धिः नाम प्राशस्त्यं भोः एतावत् मेदिनीकोशः भवता प्रदर्शितः तत्र प्रशस्तौ इत्यर्थः कुत्र वर्तते इत्युक्ते भोः उत्तरार्धं पश्यतु विद्यमाने च सादृश्य योगबद्ध्य समृद्धिषु इति समृद्धिः नाम प्राशस्त्यम् इत्यर्थः अतः अत्र समृद्ध्यर्थे नाम प्रशस्ते अर्थे सः शब्दः प्रयुक्तः यथा कमलानि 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 इति कः आशयः इत्युक्ते प्रशस्तानि कमलानि इत्यर्थः तद्वद् अत्रापि स्त्रियाः ऊर्द्वयं भवत्येव किन्तु सहोरुः इत्युक्ते पुनः किमर्थम् इत्युक्ते प्रशस्तौ ऊरु यस्याः स इत्यर्थः अनन्तरं संज्ञायाम् इति सूत्रस्य लघुव्याख्यानम् अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे द्विसप्तितमं सूत्रमिदं संज्ञायाम् अत्रापि पूर्वत् ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्ज्यात् इति अधिकारत्रयं प्रवर्तते ऊङ्तः कदृकमण्डलोश्छन्दसि इत्यस्मात् कदृकमण्डलो इत्यनुवर्तते कदृकमण्डल्वोः संज्ञायां स्त्रियाम् ऊङ् स्यात् नाम कदृशब्दात् कमण्डलशब्दाच्च संज्ञायामर्थे स्त्रियाम् ऊङ् प्रत्ययः भवति यथा कदृ ह्रस्वोकारान्तं तस्मात् अनेन सूत्रेण ऊङ् प्रत्यये कृते कद्रूः नागमाता इति एवं कमण्डलूः कमण्डलु ह्रस्वोकारान् तस्मात् ऊङ् प्रत्ययः कमण्डलूः कद्रूः इत्युक्ते नागमाता इत्युक्तं कमण्डलूः नाम चतुष्पाज्जातिविशेषः कश्चन मृगविशेषः असंज्ञायां तु संज्ञायामेव ऊङ् प्रत्ययः विधीयते संज्ञा भिन्ने अर्थे तु ऊङ् प्रत्ययः नास्ति यथा कद्रुः नाम पिङ्गलवर्णः इत्यर्थः कडारः कपिलः पिङ्गपिशङ्गौ कद्रुपिङ्गलौ इति कोशः कडारः कपिलः पिङ्गपिशङ्गौ कद्रुपिङ्गलौ ते तावत् किं जातं कद्रु इति शब्दस्य पिङ्गलवर्णः इत्यर्थः एतावता संज्ञा अत्र नास्ति इति हेतुः ऊङ् प्रत्ययः न भवति ह्रस्वान्ते भवति एवं कमण्डलुः इत्युक्ते वर्तिनां जलपात्रं कमण्डलुपाणिं छात्रमद्राक्षित् भाष्यकारणं कमण्डलुः नाम व्रतीनां जलपात्रम् अस्त्रीकमण्डलुः कुण्डी अमरकोशः नाम पात्रविशेषः एवं स्थिते अत्र शेखरपङ्क्तयः कद्रूरिति नागमातुः संज्ञा अच्छन्दोर्थम् इति छन्दसि कद्रुकमण्डलोश्छन्दसि इत्यनेनैव सिद्ध्यति इति भावः यद्यपि इतः पूर्वसूत्रं भवति अष्टाध्यायपाठक्रमे कद्रुकमण्डलोश्छन्दसि एतावत् छन्दसि ऊङ् प्रत्ययविधायकं तत् सूत्रम् एताभ्यां द्वाभ्यां शब्दाभ्यां कद्रुशब्दात् कमण्डलशब्दाच्च अत्र छन्दसि तेनैव सूत्रेण अच्छन्दोऽर्थं लोकेपि ऊङ् प्रत्ययसिद्ध्यर्थम् इदं सूत्रम् अनन्तरं शार्ङ्गरवाद्ययोङीन् इति सूत्रस्य लघुव्याख्यानम् अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे त्रिसप्ततिसूत्रमिदं शार्ङ्गरवाद्ययोङीन् इति शार्ङ्गरवाद्ययः ङीन् द्विपदं सूत्रमिदं
पूर्वोक्तरीत्या अधिकारत्रयं ज्ञाप्रातिपदिकात् स्त्रियामनुपसर्जनात् जातेरस्त्रीविषयादयोपधादित्यतः जातेः इत्यनवर्तते। शारङ्गरवः आदिः यस्मिन् सः शारङ्गरवादिः शारङ्गरवादिश्च ऐ च अनयोः समाहारः शारङ्गरवाद्ययं तस्मात् शारङ्गरवाद्ययः इति। तथा च शारङ्गरवादेः गणः शारङ्गरवादिगणे ये ये शब्दाः सन्ति तस्मात् शब्दात् एवं अयः यः अकारः तदन्ताच्च जातिवाचिनः ङीन् प्रत्ययः स्यात् इति। यथा शारङ्गरवि स्पष्टं वर्तते। शारङ्गरव इति शब्दः गणे पठितः ङीन् प्रत्यये कृते नकारणकरणमन्दलोपि यस्य चकारलोपे शारङ्गरव इ शारङ्गरवि। विशिष्टा सुप्रत्यये हल्ङ्याभ्यो दीर्घः सिद्धस्य प्रक्तमसूत्रेण सुलोपः भवति। शृङ्गारु इति प्रातिपदिकं तस्मात् अपत्यार्थे अण् प्रत्यये ओर्गुणः इति सूत्रेण गुणे यदा एतावत् किं जातं शृङ्गारु तत्र आदिवृद्धिः क्रियते तत्र शारङ्गारु ओर्गुणः शारङ्गारो एच अयवादेशस्य कृते शारङ्गारव। अत्र किं जातं गोत्रञ्च चरणैः सह इति गोत्रापत्यप्रत्ययान्तत्वेन जातित्वात् अत्र ङीष् प्रत्ययः प्राप्तः शारङ्गरव शब्दात् तद् बाधनेन अत्र ङीन् प्रत्ययः विधीयते इति। एवम् अयन्तस्य उदाहरणं भवति बैदी इति। बिद इति प्रातिपदिकम् अनुष्यानन्तर्ये बिदादिभ्यो अय् इति सूत्रेण अय् प्रत्ययः क्रियते। बिद अय् यकारस्य अनुमन्दलोपे आदिवृद्धौ बैद इति स्थिते अत्रापि पूर्ववत् गोत्रञ्जरणैः सह गोत्रापत्यप्रत्ययान्तत्वेन जातित्वात् ङीष् प्रत्यये प्राप्ते जातेरस्त्रीविषयसूत्रे ङीष् प्रत्यये प्राप्ते तदपवादते अत्र ङीन् प्रत्ययः वीतः तेन बैदी इति। अत्र वार्तिकं नृनरयोर्वृद्धिश्च नृ इत्यस्मात् नर इत्यस्मात् च प्रातिपदिकात् ङीन् प्रत्ययः प्रवर्तते वृद्धिश्च यथा नृ ङीन् नृ इ नृ इत्यतृकारस्य वृद्धिः आकार भवति रपर भवति नार इ नारी। एवं नरशब्देपि नर इ वृद्धौ नार इ यस्य चकारलोपे नारी इति। नृशब्दादपि स्त्रियां नारी नरशब्दादपि स्त्रियां नारी इत्यर्थः। अत्र शेखरकाराः अयो य इति शारङ्गरवादिति लुप्तपञ्चम्यन्तम् अत्र अय इति च षष्ठी अनुपसर्जनादिति विभक्ति विपरिणामेन अस्य विशेषणम्। एवं टिड्ढाणै इत्यत्रापि सुवचं तद्वत् अत्र पञ्चम्यन्तत्वमपि सुवचम्। ऐ यो अकारः इत्यपि पाठः क्वचिदस्माभिः कौमुद्यानुसारेण ऐ यो अकारः इत्येव। शार्ङ्गरव्यां जातिलक्षणे ङीषि प्राप्ते वचनम् अणि आदिवृद्ध्योर्गुणौ पुत्रशब्दोऽत्र पठ्यते तस्य पाठसामर्थ्यात् जातित्वाभावेऽपि ङीन् नृनरयोरिति। यद्यपि नारी इति नृशब्देन सिद्धं तथापि नरी इति तु पुंयोगे ङीषा दुर्वारं जातिग्रहण अनुवृत्य तत्र अस्य अप्रवृत्तेः नरग्रहणं व्यर्थं। तथापि नरत्वजाति मात्र प्रतिपिपादेशाय नरी इति व्यावृत्त्यर्थं तद्ग्रहणम्। अत्र आद्य अकारस्य वृद्धि लक्ष्यानुसारि व्याख्यानात्। शेखरकाराणाम् अयमाशयः तस्य धर्म्यम् इति तद्धितप्रकरणे अधिकारसूत्रं तस्मिन् अधिकारे ऋतोयु इति सूत्रं नाम रुदन्तात् प्रातिपदिकात् धर्म्यमित्यस्मिन् अर्थे अयि प्रत्ययः भवति। यथा यात्रं नाम यातुः धर्म्यं यात्रं यातृ ऋकारान्तः वर्तते ऋतोयि अयि प्रत्यये कृते यातृ अ यणादेशे ऋकारस्थाने रेफादेशे सति यातृ अं यात्रम् इति। नरा चेति वक्तव्यं नरस्य धर्म्या नारी इति। अत्र वार्तिकं तद्धितप्रकरणे जागृते श्रूयतां
ತದ್ಧಿತ ಪ್ರಕರಣೆ ತಸ್ಯ ಧರ್ಮ್ಯಂ ಇತ್ಯಧಿಕಾರೇ ಋತೋ ಇತಿ ಸೂತ್ರಂ ಯಥಾ ಯಾತುಃ ಧರ್ಮ್ಯಂ ಯಾತ್ರಂ ತಾವತಾ ಸಂಪನ್ನಂ. ತತ್ರ ಋತೋ ಇತಿ ಸೂತ್ರೇ ನರಾಚೇತಿ ವಕ್ತವ್ಯಂ ಇತಿ ವಾರ್ತಿಕಂ. ಯಥಾ ನರಸ್ಯ ಧರ್ಮ್ಯಾ ನಾರಿ ಯಾತುಃ ಧರ್ಮ್ಯಂ ಯಾತ್ರಂ ಇತಿವತ್ ನರಸ್ಯ ಧರ್ಮ್ಯಾ ನಾರಿ ಇತಿ. ಅತಃ ನೃಶಬ್ದಾತ್ ತೇನ ಸೂತ್ರೇಣ ಐ ಪ್ರತ್ಯಯಃ ಕ್ರಿಯತೆ. ಜಾಗ್ರತೆ ಶ್ರೂಯತಾಂ. ಯದ್ ಐ ಪ್ರತ್ಯಯಃ ಕ್ರಿಯತೆ ಆದಿವೃದ್ಧಿರ್ವನ್ನ ಉರ್ಕಾರಸ್ಯ ವೃದ್ಧಿಃ ಆಕಾರ ರಪರೋ ಭವತಿ. ನಾರ್ ಅನಾರ ಟಿಡ್ಢಾಣಿ ಸೂತ್ರೇಣ ಈ ಪ್ರತ್ಯಯ ಸಿದ್ಧ್ಯತೆ ನಾರಿ ಇತಿ. ಇತ್ತಂ ನೃ ನರ ಇತ್ಯುಭಾಭ್ಯಾಮಪಿ ङीपि ನಾರಿ ಇತಿ ಸಿದ್ಧ್ಯ ಗಣಸೂತ್ರಂ ನಾವಶ್ಯಕಂ. ನರಯೋರ್ ವೃದ್ಧಿಶ್ಚೇತ್ ಗಣಸೂತ್ರಸ್ಯ ಕಾ ಅವಶ್ಯಕತಾ. एतावत् किं जातं नृशब्दः ऋकारान्तः अस्ति इति हेतोः तत्र उरुन्येभ्यो ङीप्. अनन्तरं ऋतो इति सूत्रे नराचेत् वक्तव्यम् इति वार्तिकं नरशब्दात् ङीन् प्रत्यये कृते सति अटिढ्ढाणि ङीन् ङी प्रत्यये कृते नारी इति जातम्. एतावत् नृशब्दादपि नारी नरशब्दात् नारी इति सिद्ध्यति हेतोः गणसूत्रं नावश्यकम्. रूढ्या तद्धर्म्या नरत्वजाति विशिष्टैव एवञ्च अर्थभेदोऽपि नास्ति. अतः इदं गणसूत्रं व्यर्थमेव. अत एव नाम अस्य गणसूत्रस्य वैयर्थ्ये प्रमाणं प्रदर्श्यते. वास्तव्यः इति शब्दः अत्र वस्तुतः कथम् एतद्रूपसिद्धिः इत्युक्ते वसे स्तव्यत् कर्तरि निच्च इति वार्तिकानुसारेण वसुधातोः तव्यत् प्रत्ययः भवति कर्तरि भवति निद्वत् भवति इत्युक्तं. तेन निद्वत् भवति इत्युक्तत्वात् अदोबधाय सूत्रेण वसु इत्यत्र अकारस्य वृद्धौ वास्तव्य इत्येवं रीत्या कृदन्तरूपमिदम् इत्यस्माभिर्ज्ञातम्. अत्र तद्वार्तिकं प्रत्याख्यातं. कुतः प्रत्याख्यातम् इत्युक्ते वास्तु इति शब्दः अस्ति. वास्तु नाम किम् इत्युक्ते गृहरचनावच्छिन्न भूमिः इत्यर्थः. तत्र नाम तस्यां भूमौ भवः इत्यस्मिन् अर्थे वास्तुनि भवः इत्यर्थे दिगादिभ्यो यत् इति सूत्रेण यत् प्रत्ययः क्रियते. नाम वास्तु या ओर्गणे सूत्रेण उकारस्य गुणः वकारः वास्तो या वान्ते प्रत्यय वास्तव्ये इति तद्धितान्तेन रूपं सिद्ध्यति इति हेतोः वसे स्तव्यत् कर्तरि निच्च इति वार्तिकं प्रत्याख्यातं. तद्वत् अत्रापि नराचेत् वक्तव्यम् इति वार्तिकेन एव नारी रूपं सिद्ध्यति इति हेतोः नरयोर्वृद्धिश्च इति वार्तिकं इति गणसूत्रम् अनावश्यकमेव. स्पष्टमिदं तव्यत्तव्यानि इति सूत्रस्य भाष्यकैयटयोः. इदं नाम वास्तविकरूपम् एवं रीत्या सिद्ध्यति इत्यंशः तव्यत्तव्यानि इति सूत्रभाष्ये कैयटे च दृश्यते. अत्र तव्यत्तव्यानि सूत्रभाष्यं प्रसङ्गात् अत्र परिशील्यते. वसे स्तव्यत् कर्तरि निच्च वसे स्तव्यत् कर्तरि वक्तव्यः निच्चासौ भवति इति वक्तव्यं वसति इति वास्तव्यः इति स्थूलतः उक्तम्. तदनन्तरं तद्धितो वा पुनरेष भविष्यति स्पष्टं दर्पणायते. तद्धितो वा पुनरेष भविष्यति अयं तद्धितान्तः शब्दः वास्तुनि भवः वास्तव्यः इति तव्यत्तव्यानि सूत्रे भाष्ये उक्तम्. अत्र कैयटः दिगादित्वात् यत् प्रत्ययः वास्तुनि भवः वास्तव्य इति भाष्यं. वास्तुनि भवः इत्यर्थः वास्तव्यः इति कथम् इत्युक्ते दिगादित्वात् यत् प्रत्ययः. नित्यानां शब्दानां यथा कथञ्चित् अन्वाख्यानं कर्तव्यम् इति नाम वास्तविकरूपं साधनीयं. तेनैव सिद्ध्यति हेतोः पुनः तत्र वसे स्तव्यत् कर्तरि निच्च इति वार्तिकम् अनावश्यकम् इति प्रत्याख्यातं. यथोक्तं भोः वास्तविकरूपं साधनीयं. तदर्थं कश्चन उपायः. कः उपायः इत्युक्ते वार्तिकारैः कः उपायः समाश्रितः इत्युक्ते वसे स्तव्यत् कर्तरि निच्च इति वाचनस्य आश्रयणं. किन्तु भाष्यकाराः किं वदन्ति इत्युक्ते दिगादित्वात् यत् प्रत्ययः इति. अतः उपायः भिन्नः भिन्नः भवति. उपादायापि ये हेयास्तानुपायान् प्रचक्षते
ಉಪಾಯಾನಾಂಚ ನಿಯಮಃ ನಾವಶ್ಯಂ ಅವತಿಷ್ಠತೆ ನಮ ಅಯಂ ಕೃದಂತತ್ವೇನೈವ ಸ್ವೀಕರ್ತವ್ಯ ಇದು ರಾಜಾಜ್ಞಾ ನಾಸ್ತಿ ತದ್ಧಿತಾಂತೋಯಂ ಶಬ್ದಃ ಸ್ವೀಕರ್ತುಂ ಶಕ್ಯತೆ ಏವ ಇದು ಹೇತೋರೇವ ಭಗವತಾ ಭಾಷ್ಯಕೃತ ತದ್ವಾರ್ತಿಕಂ ಪ್ರತ್ಯಾಖ್ಯಾಯ ನೇದಂ ಕೃದಂತಂ ತದ್ಧಿತಾಂತಂ ಸ್ವೀಕರ್ತುಂ ಶಕ್ಯತೆ ಇತಿ ತದ್ವತ್ ನಾರೀ ಇತಿ ರೂಪಸ್ಯಾಪಿ ತತ್ರ ನರಾಚೇದ ವಕ್ತವ್ಯಂ ಇತ್ಯನೇವ ಸಿದ್ಧೇ ಸತಿ ಪುನಃ ತತ್ರ ಗಣ ನೃದರ್ಯೋರ್ವೃದ್ಧಿಸ್ಯ ಗಣಸೂತ್ರಂ ಅನಾವಶ್ಯಕಮೇವ ಇತ್ಯಾಶಯ ಅನಂತರಂ ಯಂಗಶ್ಚಾಪ್ इति सूत्रस्य लघु व्याख्यानम् अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे चतुस्सप्ततितमं सूत्रमिति यङश्चाप् इति यङः चाप् इति पदविभागः अत्रापि पूर्ववत् अधिकारत्रयं भवति अनन्तरं प्राविग्रहणे यङन्तात् यङ् इति प्रत्ययः भवति तेन तदन्तविधिः यङन्तात् स्त्रियां चाप् स्यात् चाप् प्रत्ययविधायकम् अत्र यङ् इति शब्देन यथा वनोर्च इत्यत्र वन् इति वनिप् क्वरिप् वरिप् त्रयाणां ग्रहणमित्युक्तम् अत्रापि यङ् इति शब्देन ञङ् प्रत्ययः श्यङ् प्रत्ययः उभयोर्ग्रहणं यथा ञङ् प्रत्यये आम्बष्ठ्या इति आम्बष्ठस्य अपत्यम् इत्यस्मिन् अर्थे वृद्धेत् कोसला जादाञ् इति सूत्रेण ञङ् प्रत्ययः विधीयते नाम आम्बष्ठ ञङ् यकार नकार मंदलोपे आम्बष्ठाय यस्य चकारलोप आम्बष्ठ्य तस्मात् नाम अयं ञङन्तः अस्ति इति हेतोः अनेन सूत्रेण स्त्रियां च प्रत्यये कृते आम्बष्ठ्या इति एवं श्यङ् कारीशगन्ध्या चाप् कथं करीशगन्धि इति प्रातिपदिकम् अपत्यार्थे अण् प्रत्ययः क्रियते अणयोरणार्षयोः गुरूपोत्तमयोः श्यङ् अण्णन्तात् श्यङ् नाम कारीशगन्धि या यस्य इति चाकारलोपे कारीशगन्ध्य प्रकृत सूत्रेण च प्रत्यये सति कारीशगन्ध्या इति अत्र वार्तिकं शाद्ययश्चावाच्यः इति नाम यत्र पूर्वं शकारः तदनन्तरं यै श्रूयते चेत् यै तत्रापि सूत्रकारेण किमुक्तं यङन्तात् यथा ञङ् यङ् वर्तते श्यङ् यङ् वर्तते किन्तु शाद् यय ययन्तादिपि भवति कीदृशयन्तात् यत्र ययः पूर्वं शकारः वर्तते यथा पौतिमाश्या इति पूतिमाश इति शब्दः तत्र अपत्यार्थे गर्गादित्वात् यै आदिवृद्धिर्भवति पौतिमाश्या ययन्तः अयं शब्दः वर्तते शकारः पूर्वं वर्तते तेन अनेन वार्तिकेन च प्रत्यये कुर्ये सति पौतिमाश्या इति भवति इति वार्तिकाराणाम् आशयः अत्र शेखरकाराः यङश्चाप् पकारः याडापः इत्यत्र सामान्यग्रहणात् यङश्चाप् पकारस्य प्रयोजनं किम् इत्युक्ते याडापः इत्यत्र आप् शब्देन नाम टापु डापु चाप् त्रयाणां ग्रहणार्थम् इति चकारस्य द्व्यनुबन्धकत्वसम्पादनद्वारा सामान्यग्रहण अभिघातकत्वेन चारितार्थेऽपि आम्बष्ठ्या आवट्ट्या इत्यादौ परत्वात् चित् स्वरः पित् स्वरं बाधते इति बोध्यं शाद्यय इति एवञ्च गौकक्ष्यशब्दस्य गर्गादिययन्तस्य उदीचामते अनेनैव चापः सिद्धेः सः क्रौड्यादिषु न पाठ्यः संप्रसारणन्तु तस्य नेष्टम् इति स्पष्टं भाष्ये अत्र नागेशाशयः चाप् प्रत्यये यङश्चाप् पकारेण याडापः इत्यत्र टाप् डापोरिव चापोऽपि ग्रहणं भवति तदर्थम् अत्र पकारः उक्तः आम्बष्ठ्यायै कारीशगन्ध्यायै यथा रमायै इत्यत्र तत्र टाबन्तस्य विषये याडापः इति याड् भवति एवं चाप् विषयेऽपि आम्बष्ठ्यायै एवं कारीशगन्ध्यायै इति अत्र प्रश्नः भोः चाप् प्रत्ययः इत्युक्तम् अयं चाप् प्रत्ययः चिदपि भवति पिदपि भवति चकारस्य संज्ञा चित् पकारस्य संज्ञा पित् अतः चाप् प्रत्ययान्तः शब्दः यः वर्तते तत्र आम्बष्ठ्या इत्यादि तत्र किं चित् स्वरः कर्तव्यो वा नो चेत् पित् स्वरो वा इति समाधानम् उच्यते अनुदातौ सुप्पितौ इति सूत्रापेक्षया
चितः इति सूत्रं परं भवति इति हेतोः चित् स्वरः नाम अन्तोदात्त एव परः भवति इति स एव अत्र भवति इति। अनन्तरं शाद्ययश्चाप् वाच्यः इति वार्तिकं पौतिमाश्य इति उदाहरणं शाद्ययश्चाप् पौतिमाश्य इति कौमुदी गोकक्षः गर्गादौ गणे पठितः तेन ययि प्रत्ययः भवति गौकक्ष्यः। अत्र जागृते श्रूयतां प्राचाष्पतद्धितः इति सूत्रेण ङीष् प्रत्ययः गौकक्ष्यायणि नाम प्राचां मते गौकक्ष्यायणि इतरेषां मते तु गौकक्ष्या इति। इदानीम् उदीचां मते चापि कृते गौकक्ष्या नाम प्राचां मते तु श्प प्रत्यये गौकक्ष्यायणि उदीचां मते चा प्रत्यये भवति गौकक्ष्या। एवं स्थिते अयं शब्दः गौकक्षा शब्दः क्रौड्यादिगणे पठितः। किं प्रयोजनम् इत्युक्ते तेन क्रौड्यादिभ्यश्च इति सूत्रेण शङ् प्रत्ययं विधाय गौकक्षा इति साधनार्थमिदम् प्रकृतवार्तिकेन एव सिद्धत्वा आवश्यकं। तर्हि सत्यं भोः तत्तु सिद्ध्यति किन्तु गौकक्षीपुत्रः इत्यत्र सम्प्रसारणं तत् कथम् इति चेत् भाष्ये तदनङ्गीकारात् अत्र सम्प्रसारणं न भवति। अतः गौकक्षीपुत्रः इत्यत्र सम्प्रसारणघटितं रूपं न साधु। तर्हि किं भवेत् गौकक्ष्यापुत्र इत्येव भविष्यति। प्रकृतसूत्रे भाष्ये अयं विचारः दृश्यते कथं शाच्ययश्चाप् वाच्यः नाम शादेयश्चाप् वाच्य इति कौमुद्यां शाच्ययश्चाप् वाच्यः शार्कराक्ष्या पौतिमाश्य कौमुद्यां पौतिमाश्य उदाहरणं तत्र शार्कराक्ष्या इति तत्राप्ययमर्थः गौकक्षा शब्दः क्रौड्यादिषु पठ्यते स न पठितव्यः। यदि न पठ्यते गौकक्षीपुत्र इति सम्प्रसारणं न प्राप्नोति इति शङ्का। तदानीम् उच्यते इष्टमेव एतत् सङ्गृहीतं गौकक्ष्या पुत्र इत्येव भवितव्यम्। एवं हि सौनागाः पठन्ति शङः सम्प्रसारणे गौकक्ष्यायाः प्रतिषेधः इत्येवं तत्र सम्प्रसारणं न भवति। अत एव सौनागाः शङः सम्प्रसारणे गौकक्षायाः प्रतिषेधः गौकक्षा इत्यत्र सम्प्रसारणं न भवति स्पष्टमुक्तं। तथा च वार्तिकेन इदं सिद्ध्यति इति हेतोः पुनः अत्र वार्तिकेन सिद्ध्यति हेतोः गौकक्षा शब्दः तत्र न पठनीयः इति। अनन्तरम् अन्ते यूनस्तिः इति सूत्रस्य आदौ लघुव्याख्यानं क्रियते। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे सप्तसप्ततमं सूत्रमिदं यूनस्तिः प्राग्वत् ज्ञाप्रातिपदिकात् स्त्रियाम् अनवसर्जनात् इत्यधिकारत्रयं तद्धिताः इत्यधिक्रियते। युवन् शब्दात् यौवनः पञ्चम्यन्तं नाम युवन् शब्दात् ति इति प्रत्ययः भवति स्त्रियां स च तद्धितः युवतिः इति युवन् ति ति प्रत्ययस्य तद्धितत्वेन युवन् ति इति तद्धितान्तत्वात् कृतसमासाश्च तेन स्वादयः भवन्ति नलोपप्रासूत्रनकारस्य लोपः भवति युवतिः। वस्तुतस्तु लिङ्गविशिष्टपरिभाषया एव सिद्धे अत्र तद्धिताधिकारः नावश्यक उत्तरार्थः तद्धिताधिकारः। कुतः इत्युक्ते युवन् शब्दस्य प्रातिसंज्ञा वर्तते इत्युक्ते तर्हि प्रातिग्रहणे लिङ्गविशिष्टस्य ग्रहणमिति तत्र प्रातिगत्वम् अस्ति एव इति हेतोः उत्तरार्थं। तर्हि अत्र करणं किमर्थम् इत्युक्ते अत्र करणेन परिभाषायाः अनित्यत्वं बोध्यते तदर्थम् अत्र पठितम्। एवं स्थिते युवती इति ईकारान्तस्त्रीलिङ्गशब्दोऽप्यस्ति तत् कथम् इति चेत् तत्र तु यु मिश्रणे अमिश्रणे च इत्यस्मात् धातोः वर्तमाने लटि लटः स्थाने शत्रुशान च प्रथमासमानधिकरणसूत्रेण शत्रु आदेशे शत्रन्ते सति युवती उगितश्चेत् युवती इति भवति इति। अत्र शेखरकारणम् अत्यन्तं स्वल्पः ग्रन्थः वर्तते। युवनस्तिः ऋण्येभ्य इति ङीपोपवादः वस्तुतः युवन् शब्दः नान्तः वर्तते ऋण्येभ्यगमि सूत्रेण ङी प्रत्यये प्राप्ते तदपवादतया ति प्रत्ययः विधीयते। उत्तरार्थ इति अत्र तद्धिताधिकारः उत्तरार्थ इति। इह करणं किमर्थम् इत्युक्ते तदनित्यत्वज्ञापनार्थम् इत्युक्ते प्रातिग्रहणे लिङ्ग्विस्टिक्स् ग्रहणे परिभाषा अनित्यत्वज्ञापनार्थम् अत्र
कृतम् इत्यर्थः। अत्र नागेशास्य सुस्पष्टः वर्तते। अनया रीत्या अस्मिन् पाठे आदौ ऊरूत्रपदादौपम्ये इति सूत्रस्य विचारः कृतः। ततः संहितशफलक्षणवामादेश्च संज्ञायां शार्ङ्गरवाद्ययोङीन् यङश्चाप् यूनस्तिः इत्येव षण्णां सूत्राणां व्याख्यानमत्र सम्पन्नम्। एतावता स्त्रीप्रत्ययप्रकरणविचारः समाप्तिं गतः इति शम्।